श्रीमद्रामायणे सुन्दरकाण्डे षोडशः सर्गः। प्रशस्यतु प्रशस्तव्यां सीतां तां हरिपुङ्गवः गुणाभिरामं रामं च पुनश्चिन्तापरो भवते समुहूर्तम् इव ध्यात्वा बाष्पपर्याकुलेक्षणः सीतामाश्रित्य तेजस्वी हनुमान् विललापः। मान्या गुरुविनीतस्य लक्ष्मणस्य गुरुप्रिया यदि सीतापि दुःखार्ता कालो हि दुरतिक्रमः। रामस्य व्यवसायज्ञा लक्ष्मणस्य च धीमतः नात्यर्थं क्षुप्यते देवी गङ्गेव जलदागमे तुल्यशीलवयोवृत्ता तुल्याभिजनलक्षणा राघवोर्हति वैदेहीं तं चेयम् असितेक्षणा तां दृष्ट्वा नवहेमाभां लोककान्तामिव श्रियं जगाम मनसा रामं वचनं चेदमब्रवीत् अस्या हेतोर्विशालक्ष्या हतो वालिमहाबलः रावणप्रतिमो वीर्ये कबन्धश्च निपातितः विरादश्च हतः संख्ये राक्षसो भीमविक्रमः वने रामेण विक्रम्य महेन्द्रेणेव शम्भरः 14,000 रक्षसां भीमकर्मणा निहतानि जनस्थाने शरैरग्निशिखोपमैः काश्च निहतः संख्ये त्रिशिराश्च निपातितः दूषणश्च महातेजा रामेण विदितात्मना ऐश्वर्यं वानराणां च दुर्लभं वालिपालितम् अस्या निमित्ते सुग्रीवः प्राप्तवान् लोकसत्कृतं सागरश्च मया क्रान्तः श्रीमान् नदनदीपतिः अस्या हेतोर्विशालाक्ष्याः पुरी चेयं निरीक्षिता यदि रामः समुद्रान्तां मेदिनीं परिवर्तयेत् अस्या कृते जगच्चापि युक्तमित्येव मे मतिः राज्यं वा त्रिषु लोकेषु सीता वा जनकात्मजा त्रैलोक्यराज्यं सकलं सीताया नाप्नुयात् कलाम् इयं सा धर्मशीलस्य मैथिलस्य महात्मनः सुता जनकराजस्य सीता भद्रुदृढव्रता उत्थिता मेदिनीं भित्त्वा क्षेत्रे हलमुखक्षते पद्मरेणुनिभैकीर्णा शुभैकेदारपांशुभिः विक्रान्तस्यार्यशीलस्य संयुगेष्वनिवर्तिनः स्मृषा दशरथस्यैषा ज्येष्ठा राज्ञो यशस्विनी धर्मज्ञस्य कृतज्ञस्य रामस्य विदितात्मनः इयं साधयिता भार्या राक्षसी वशमागता सर्वान् भोगान् परित्यज्य भद्रस्नेहबलात्कृता अचिन्तयित्वा दुःखानि प्रविष्टा निर्जनं वनं सन्तुष्टा फलमूलेन भद्रशुश्रूषणे रता या परां भजते प्रीतिं वने वनेऽपि भवने यता सेयं कनकवर्णाङ्गे नित्यं सुस्मितभाषिणी सहते यातनामेताम् अनर्थानाम् अभागिनी इमां तु शीलसम्पन्नां द्रष्टुमिच्छति राघवः रावणेन प्रमथितां प्रभामिव पिपासितः अस्या नूनं पुनर्लाभात् राघवप्रीतिमेष्यति राजा राज्यात् परिभ्रष्ट पुनः प्राप्येव मेदिनीं
कामभोगैः परित्यक्ता हीना बन्धुजनेन च धारयति आत्मनो देहं तत्समागमकाङ्क्षिणी नैषा पश्यति राक्षस्यो नेमान् पुष्पबलद्रुमान् एकस्तहृदया नूनं राममेवानुपश्यति भर्ता नाम परं नार्या भूषणं भूषणादपि एषा विरहिता तेन भूषणार्हा न शोभते दुष्करं कुरुते रामो हीनो यतनया प्रभुः धारयति आत्मनो देहं न दुःखेनावसीदति इमाम् असितकेशान्तां शतपत्रनिवेक्षणां सुखार्हां दुःखितां दृष्ट्वा ममाभिवेदितं मनः क्षितिक्षमा पुष्करसन्निभक्षि या रक्षिता राघवलक्ष्मणाभ्यां सा राक्षसीभिर्विकृतेक्षणाभिः संरक्षते सम्प्रति वृक्षमूले हिमहतनलिनीव नष्टशोभा व्यसनपरम्परयाधिपीड्यमाना सहचररहितैव चक्रवाकी जनकसुता कृपणां दशां प्रपन्ना अस्या हि पुष्पावदनाग्रशाखाः शोकं दृढं वै जनयन्त्यशोकाः हिमव्यपायेन च शीतरश्मिः अभ्युद्दितो नैकसहस्ररश्मिः इत्येवमत्तं कपिरन्ववेक्ष्य सीतेयमित्येव निविष्टबुद्धिः संश्रित्य तस्मिन् निशसादवृक्षे बलिहरीणां ऋषभस्तरस्वी इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे षोडशः सर्गः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आंजनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय।